प्रातस्मरामि रघुनाथमुखारविन्दम् मन्दस्मितं मधुरभाषि विशालभालम् कर्णावलम्बि चलकुण्डलशोभिगण्डम् करणान्तदीर्घनयनं नयनाभिरामम् प्रातर्भजामि रघुनाथकरारविन्दम् रक्षो गणाय भयदं वरदं निजेभ्यः यद्राजसंसदि विभज्य महेशचापम् सीताकरग्रहणमङ्गलमापसद्यः प्रातर्भजामि रघुनाथपदारविन्दम् पद्माङ्कुशादिशुभरेखिसुखावहं मे योगीन्द्रमानसमधुव्रतसेव्यमानम् शापापहं सपदि गौतमधर्मपत्न्याः प्रातर्वदामि वचसा रघुनाथ नाम वाग्दोषहारि सकलं शमलं निहन्ति यत्पार्वती स्वपतिना सह भोक्तुकामा प्रीत्या सहस्रहरिनाम समञ्जजाप प्रातःश्रये श्रुतिनुतां रघुनाथमूर्तिम् नीलाम्बुदोत्पलसितेतररत्ननीलाम् आमुक्तमौक्तिकविशेषविभूषणाढ्याम् ध्येयां समस्तमुनिभिर्जनमुक्तिहेतुम् यश्लोकपञ्चकमिदं प्रयतः पठेद्धि नित्यं प्रभातसमये पुरुषः प्रबुद्धः श्रीरामकिङ्करजनेषु स एव मुख्यो भूत्वा प्रयाति हरिलोकमनन्यलभ्यम्।